एष रेडियो नेपालः सम्प्रति समाचाराः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः वीरचिकित्सालयः स्वास्थ्य क्षेत्रस्य आधारस्तम्भोऽस्तीत्यतः उपचारस्य क्रमे रोगिणां वेदनायाः प्रस्तुतेः अवस्थायाः रोदनत्वेन कार्यं कर्तुं निर्दिशति। चिकित्सा विज्ञान राष्ट्रिय प्रतिष्ठानस्य पदाधिकारिभिः सह ह्यः विहिते विमर्शने प्रधानमन्त्री प्रचण्डः वीरचिकित्सालयात् जनतया प्राप्तया सेवया गुणस्तरीयया सुलभया च भाव्यमिति प्रावोचत्। वीरचिकित्सालयेन याचितानि स्रोतसाधनानि प्रदातुं सर्वकारः प्रयासरतोऽस्तीति चर्चयन् प्रधानमन्त्री प्रचण्डः वीरचिकित्सालयेन जनतया अनुभवनत्वेन स्वस्य सेवां प्रदापयितुं बलं प्रादात्। विमर्शने प्रतिष्ठानस्य उपकुलपतिः डाक्टर भूपेन्द्र कुमार बस्नेत चिकित्सालये रुग्णानां चापः अत्यधिको भवतीति ज्ञापयन् वीरचिकित्सालयाय आवश्यकानि स्रोतसाधनानि प्रदापयितुं प्रधानमन्त्रिणम् अन्वरुणत् इति प्रधानमन्त्रिणः नैज सचिवालयेन ज्ञापितं वर्तते। अद्य नेपालस्य एकीकरणाभियानस्य नेतृत्वकर्तुः पृथ्वीनारायण शाहस्य 3शततमी जन्मजयन्ती विविधैः कार्यक्रमैः सह समायोज्यमाना वर्तते। दिनमेतत् राष्ट्रिय एकता दिवसस्य रूपेण च समायोज्यते। पृथ्वीनारायण शाहस्य नेतृत्वे एकोत्तराष्टादशशततमे वैक्रमाब्दे नुवाकोट विजयात् प्रारब्धेन नेपालस्य एकीकरणाभियानेन तात्कालिकानि 52 राज्यानि एकीकृत्य आधुनिक नेपालस्य आधारशिला निर्मिता आसीत्। सर्वासां जातीनां भाषाभाषिणां च राष्ट्रिय एकतायाः प्रवर्तकस्य पृथ्वीनारायण शाहस्य दिव्योपदेशस्य रूपेण संकलिताः विचाराः इदानीमपि सान्दर्भिकाः मन्यन्ते। एतदवसरे विभिन्नानां संघ संस्थानाम् आयोजनायां सवाद्यवादनं सांस्कृतिक प्रदर्शन्या सह सिंहप्रासादस्य पश्चिमद्वारवर्तिन्यां पृथ्वीनारायण शाहस्य प्रतिमायां माल्यं समर्प्यते। पृथ्वी जयन्त्याः राष्ट्रिय एकता दिवसस्य च उपलक्ष्ये सर्वकारेण अद्य आराष्ट्रं सार्वजनिकावकाशः प्रदत्तो वर्तते। अवसरेऽस्मिन् राष्ट्रपति प्रभृतिभिः नेतृभिः शुभकामना सन्देशाः प्रदत्ताश्च सन्ति। शुभकामना सन्देशे राष्ट्रपतिः रामचन्द्र पौडेलः निगदति पृथ्वीनारायण शाहस्य दिव्योपदेशः अद्यापि तथैव लोकप्रिय सान्दर्भिकश्च वर्तते। सन्देशे असौ कथयति पृथ्वीनारायण शाहस्य दिव्योपदेशः अर्थतन्त्रस्य निर्माणाय राष्ट्रप्रेम्णे प्रतिवेशी राष्ट्रैश्च कूटनीतिक सम्बन्धस्य स्थापनाय अधुनापि मार्गदर्शकरूपेण विद्यमानः वर्तते। अवसरेऽस्मिन् राष्ट्रपतिना पौडेलेन राष्ट्रनिर्मातारं शाहं प्रति श्रद्धासुमनसः अर्पयित्वा पृथ्वीनारायण शाहेन लघुराज्यानि एकीकृत्य आधुनिक नेपालस्य निर्माणं विहितम् अस्मै अभियानाय इतिहासस्य विभिन्न कालखण्डेषु अस्माकं वीरपूर्वजैः नैरन्तर्यं च प्रदत्तमस्ति इति हेतोः अद्य सार्वभौमः स्वतन्त्रश्च नेपालोऽस्तीति निगद्य सगर्वम् अस्माभिः वक्तुं शक्यावस्थास्तीति प्रोक्तं वर्तते। अवसरेऽस्मिन् उपराष्ट्रपतिना रामसहाय प्रसाद यादवेन प्रदत्ते सन्देशे नेपालस्य स्वतन्त्रतां सार्वभौमिकतां भौगोलिकीम् अखण्डतां राष्ट्रिय एकतां च संरक्ष्य जनतायाः सार्वभौमाधिकाराणां स्वायत्ततायाः सुशासनस्य च अधिकारान् आत्मसात् कृत्य राष्ट्रस्य समृद्धये क्रियाशीलाः भवितुं सर्वे आहुताः वर्तन्ते। बहुजातीय बहुभाषिक बहुसांस्कृतिक बहुधार्मिक भौगोलिक विविधतां प्रति सद्भावं संस्थाप्य सम्पूर्ण राष्ट्रस्य हिताय सम्पूर्ण नेपालिनां एकतां च प्रति समर्पणस्य दिवसस्य रूपेण राष्ट्रिय एकता दिवसः समायोजितः सन् अस्माकं मौलिक परिचयस्य रक्षणं विविधतायाः एकतायाः पृष्ठपोषणं चैव न अपितु अस्माकं विविधतायुक्त संस्कृतेः परिचयस्य परम्परायाश्च एकाकारं कृत्वा अन्ततः नेपाली राष्ट्रियतां सुदृढां विधातुं सहयोगो मिलतीति शुभकामना सन्देशे उपराष्ट्रपतिना यादवेन
प्रोक्तम वर्तते। अवसरेऽस्मिन् शुभकामना सन्देशं प्रददति पूर्व राष्ट्रपतिः विद्यादेवी भण्डारी गदति पृथ्वीनारायण शाहस्य नेतृत्वे मार्गदर्शनेन च प्रारब्धेन नैपालैकीकरणेन राष्ट्रस्य स्वाधीनतां सार्वभौमिकतां च संरक्षितुम् आधारः निर्मितो वर्तते। वर्तमानार्थिक वर्षस्य पञ्चानां मासानाम् अवधौ वार्षिक बिन्दुगता उपभोक्तृ मुद्रास्फीतिः 0.954 अंकै अस्तीति नेपाल राष्ट्र कोषागारेण ज्ञापितं वर्तते। गत वर्षस्य मार्गशीर्ष मासस्य मुद्रास्फीतिरियं 0.63 अंकैः आसीत्। नेपाल राष्ट्र कोषेण ह्यः सार्वजनिकृते वर्तमानार्थिक वर्षस्य पञ्चानां मासानां देशस्य वर्तमानार्थिक वित्तीय स्थितेः प्रतिवेदने गत मार्गशीर्ष मासे घृततैल व्यञ्जन मांसानां मूल्ये न्यूनता आगतास्ति। नेपाल तैल निगमेन शिलातैलीय पदार्थानां मूल्यं 12 न्यूनीकृतमस्ति। गत कार्तिक मासस्य तुलनायां मार्गशीर्ष मासे व्यञ्जन फल शर्करा प्रभृतीनां वस्तूनां मूल्ये न्यूनता आगतास्ति। त्यतः मुद्रास्फीतौ अपि न्यूनचापः आगतोऽस्तीति उल्लिखितं वर्तते। आयातः 0.4%, निर्यातः 0.1%, सम्पूर्ण व्यापार हानिः 0.1% च अंकैः न्यूनीभूता वर्तते। विप्रेषणा प्रवाह नेपाली रूप्यकेषु 0.67, अमेरिका देशीय डलर मुद्रायां 0.75 च अंकैः वर्धिता वर्तते। सर्लाही जनपद न्यायालयेन बलात्कारस्य न्यायिक प्रकरणे आरोपितं रामबहादुर बमजन इत्यमुं प्रामाण्य पुष्टि विमर्शनाय कारागारं प्रेषयितुम् आदिष्टं वर्तते। सर्लाही जनपद न्यायालयस्य न्यायाधीशेन विष्णुप्रसाद रेग्मिणा ह्यः बमजन इत्यमुं प्रामाण्य पुष्टि विमर्शनाय कारागारे स्थापयितुम् आदिष्टमस्ति। बमजम इत्यमुं प्रामाण्य पुष्टि विमर्शनाय कारागारे प्रेषयितुम् आदिष्टमस्ति। बमजन महोत्तरी जनपदस्य जलेश्वरवर्तिनं कारागारं प्रेषितो वर्तते इति च सर्लाही जनपद न्यायालयस्य श्रेष्ठतारपदीयः सदन अधिकारी अज्ञापयत्। प्रतिवादिनः साक्षिणम् आगामिनो माघमासस्य 7 दिवसे स्वस्य प्रस्तुत्यै न्यायालये उपस्थातुम् न्यायालयेन आदिष्टं चास्तीति च श्रेष्ठतारपदीयः अधिकारी अज्ञापयत्। राष्ट्रपतिना रामचन्द्र पौडेलेन सह आयरल्याण्ड देशस्य उपरितन सभायाः अध्यक्षेण जेरी बुट्टिमेर इत्यनेन शिष्टाचार मेलनं विहितं वर्तते। शीतलनिवासवर्तिनि राष्ट्रपति भवने सम्पन्ने मेलने राष्ट्रपति पौडेलः सर्वकारस्य प्राथमिकता सबलार्थिक विकासो वर्तते। अनेन लोकतन्त्रं समावेशी ताम संघीयतां च संस्थागतीकर्तुं योगदानं विधीयते इत्यत्र नेपाली जनता विश्वस्ता वर्तते इत्यवोचत्। राष्ट्रपतिः पौडेलः नेपाल आयरल्याण्ड देशयोः सौहार्दपूर्णं सम्बन्धं सुदृढं विधाय भविष्यति द्विपक्षीय बहुपक्षीयेषु क्षेत्रेषु पारस्परिक हिताय सहकार्येण अग्रे वर्धनीयम् इत्यत्र बलं प्रादादिति राष्ट्रपतेः कार्यालयेन ज्ञापितं वर्तते। इति समाचाराः।